मानिगाङ्गदवच्चनाहं विश्वे देवासो अधिवोचतामे दैवी ईश्वरर्वीरर्णः कृणोत विश्वे देवास इह वीरजध्वम् माहास्महि प्रजया मातनोभिर्मारधामद्विषते सोमराजन् अग्निर्मन्यन् प्रतिनदन् पुरस्तादब्दो गोपाः परिपाहिनस्त्वम् प्रत्यञ्जोयन्तो निगुतः पुनस्ते महीषाम् चित्तम् प्रबुधा विनेशत् धाता धातॄणाम् भुवनस्यजस्पतिर्देवगं सवितारमभिमातिषाहम् इमै यज्ञमश्विनो भाः बृहस्पतिर्देवा पान्तु यजमानन्यर्थात् उरुव्यजानो महिषः सर्वयगुंसदस्मिन् हवे पुरुहूतः पुरुक्षु स नः प्रजायै हर्यश्वमृडयेन्द्रमानो रीरिषो मापरादाः येन सपत्ना अपते भवन्विन्द्राग्निभ्यामवबाधा महेतान् वसवो रुद्रा आदित्या उपरिस्पृशम् मोग्रम् चेत्तारमतिराजमग्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धः इमन्नो यज्ञम् विहवेजुषस्वास्य कुर्मो हरिवो मेदिनम् त्वा ॐ देवीम् वाचमजनयन्त देवाः ताम् विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेशमूर्जम् दुहानाम् धेनुर्वागस्मानुपजुष्टुतैतु अयम् मुहूर्तः सुमुहूर्तो अस्तु वन्दे लक्ष्मीपतिम् देवम् शङ्खचक्रगदाधरम् विद्यामूर्तिम् हयग्रीवम् शब्दार्थज्ञानलब्धये अमृतात्माधमेघापमृताहरणम् विभुम् पाञ्चरात्रागमाचार्यम् वन्दे वैकुण्ठभूपतिम् श्रीशेषपक्षीश्वरपद्मगर्भ शेनेशमुख्यान् प्रतिबोधयन्तम् श्रीपाञ्चरात्रागमशास्त्रमाद्यम् विष्णुं सदाहं शरणं प्रपद्ये ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीलक्ष्मीनारायणाभ्यां नमः श्रीसीतारामाभ्यां नमः श्रीभूनीला अलर्मेळ्मङ्गा समेत श्रीनिवासपरब्रह्मणे नमः केशवादिचतुर्विंशतिमूर्तिभ्यो नमः पराङ्कुशपरकालयामुनयतिवरादिपूर्वाचार्येभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो नमः दर्भेष्वासीनः दर्भान् धारयमानः पवित्रवाणिः प्राणानायम्य देशकालौ संकीर्त्य श्री गोविंद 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 महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरप्रदेशे कृष्णाकावेर्योर्मध्यदेशे श्रीपद्मावतीदेव्याः दिव्यसन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये श्रीविश्वावसुनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ कर्काटकमासे कृष्णपक्षे नवम्यां शुभतिथौ भृगुवासरयुक्तायाम् अश्विनी नक्षत्रयुक्तायां
शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायाम् अस्यां वर्तमानायां शुभतिथौ यस्य देवदेवस्य भगवतो नारायणस्य श्री श्रीनिवासस्वामिनः दिव्यकृपाकटाक्षसिद्ध्यर्थम् अस्याः देवदेव्याः श्री पद्मावती नायक्याः सन्निधौ अनुष्ठीयमान कर्काटकमास भृगुवार संदर्भे सायंकाल समये देव्याः प्रीत्यर्थं लक्ष्मी पूजा कर्मणि सकल शुद्ध्यर्थं वृद्ध्यर्थं अभ्युदयार्थं च सकल कार्य निर्विघ्नता सिद्ध्यर्थं आदौ विश्वक्सेनाराधनं करिष्ये तदंग पात्रासाधनं करिष्ये इति संकल्प्य पात्रे ओम श्रीं श्रीजय अर्घ्यरूपिण्यै नमः त्यर्घ्यं परिकल्पयामि गंगाजै प्रियकराजै पाद्यरूपिण्यै नमः इति पाद्यं परिकल्पयामि सरस्वत्यै अमृतरूपिण्यै आजमनीयात्मन्यै नमः त्याजमनीयं परिकल्पयामि वरुणाय स्नानीयात्मने नमः स्नानीयं परिकल्पयामि शान्त्यै शुद्धोदकरूपिण्यै नमः शुद्धोदकं परिकल्पयामि पात्रे विरजानद्यै नमः आगच्छागच्छेति विरजानदीं ध्यात्वा विश्वक्सेनकूर्चेषु ओं भूः विश्वक्सेनमावाहयामि ओं भुवः विश्वक्सेनमावाहयामि ओं सुवः विश्वक्सेनमावाहयामि ओं भूर्भुवः सुवः विश्वक्सेनमावाहयामि अस्मिन् विदर्भकूर्चे आवाहितं विश्वक्सेनं ध्यायामि विश्वक्सेनं सकलविबुधप्रौढजैन्याधिनाथं मुद्राचक्रे करदलयुगे शङ्खदण्डौ दधानं मेघश्यामं सुमणिमकुटं पीतवस्त्रं शुभाङ्गं ध्यायेद्देवं दलितधनुजं सूत्रवत्या समेतं श्रीमान् सूत्रवतीनाथो गजाश्वमुखदेविजः प्रसन्नवदनः शान्तः प्रभाकरतमप्रभः वेत्रवाणिर्षिकेशो विश्वरक्षापराजनः भक्तान्तराजविध्वंसी आर्यामाद्यकृपानिधिः विश्वक्सेनं चतुर्बाहुं शङ्खचक्रगदाधरम् आसीनं तर्जनीहस्तं विश्वक्सेनं तमाश्रजे विश्वक्सेनाय नमः आगच्छागच्छेत्यावाक्य प्रणामादिमुद्रां दर्शयामि विश्वक्सेनमुद्रां प्रदर्श्य विश्वक्सेनाय नमः हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकेन स्नपयामि ॐ आपोहिष्टामजो भुवस्तान ऊर्जे दधातन महेरणागतक्षते यो वश्यवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मारङ्गमामभो यस्य क्षया गजन्वथ आपो जनगधातनः नमः औपचारिकेन स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थम् उपवीतार्थम् ऊर्ध्वपुण्ड्रार्थम् अक्षतान् समर्पयामि परिमलगन्धं समर्पयामि पुष्पान् समर्पयामि पुष्पैः पूजयामि ॐ आचक्र ॐ श्रीमते नमः ॐ सेनेशाय नमः ॐ सर्वपालकाय नमः ॐ शोभनाङ्गाय नमः ॐ मणिकुण्डलधराय नमः ॐ तप्तकाञ्चनभूषणाय नमः ॐ करिवक्त्राय नमः ॐ हरिप्रियाय नमः ॐ सर्वशास्त्रतत्त्वज्ञाय नमः सर्वाभीष्टफलप्रदाय नमः विश्वक्सेनाय नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूपमाघ्रापयामि मङ्गलवाद्यम् ओम मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरभृताय जातमग्निं कविगुं सम्राजवधिजनानामासन्नापात्रं जनयन्त देवाः भग्निर्ऋतिं मम पशोगस्य मह्यमावह जीवनं जदिशो दिश धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रा समस्त यथा संभवित फलानि निवेदयामि ओं भूर्भुवः सुवः अस्त्राजपट्कवचायुहम् ओं हं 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 इदमिदं गृहाण स्वाहा ग्रासमुद्रया निवेद्य ओं मुखवासार्थं ताम्बूलं समर्प्य ताम्बूलानन्तरं शुद्ध आचमनीयं समर्पयामि मङ्गलनीराजनं सन्दर्शयामि गोड्मेलम् ओम विश्वक्सेनाय विद्महे वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात् अनया ध्यानावाहनादि षोडशोपचार पूजया विश्वक्सेनः सुप्रीतः सुप्रसन्नः वरदा भवतु उत्तरे शुभकर्मण्य विघ्नमस्त्विति अनुगृह्णन्तु भवन्तः
उत्तरे शुभकर्मण्य विघ्नमस्तु विश्वक्सेनं यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च विश्वक्सेन प्रसाद सिद्धिरस्तु पुनः प्राणानायम्य संकल्प्य शुद्ध्यर्थं वृद्ध्यर्थं अभ्युदयार्थं च श्री वासुदेव पुण्याः वाचनं करिष्ये इति संकल्प्य कुंभे ओम यम इति शोषयामि ओम रम इति दाहयामि ओम वम इति प्लावयामि ओम श्रीं सुरभ्यै नमः कुंभमूले ओम ब्रूं ढ्रुं आधारशक्त्यै नमः ओम ह्रूं कुर्मकालाग्रजे नमः ओम हां अनन्ताय नमः ओम धं धरण्यै नमः ओम धं धर्माय नमः ओम यं ज्ञानाय नमः ओम मं वैराग्याय नमः ओम मं ऐश्वर्याय नमः ओम मं अधर्माय नमः ओम मं अज्ञानाय नमः ओम मं अवैराग्याय नमः ओम मं अनैश्वर्याय नमः तदुपरि द्वादशदलयुताय कर्णिकाकेशरयुताय अव्यक्तपद्माय नमः ओम भद्रासनाय नमः इति भद्रपीठं परिकल्पयामि अस्मिन् कुंभे तस्मिन् ओम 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 परमधामावस्थित मदनुग्रहकाम्यज उद्यतावतार इहाभिमत मंत्रसिद्धिज मंत्रशरीरों नमो नमः ओम रं सहस्रारहुं फट् भगवन् सुदर्शनाय नमः आगच्छे गच्छेत्यावाक्य प्रणामादिमुद्रां दर्शयामि चक्रमुद्रां दर्शयामि स्फुरत्सहस्रारशिखादितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशविष्णोः चक्रं ददाहं शरणं प्रपद्ये श्री विजयवल्लीनायिका समेत महासुदर्शनाय नमः आवाहयामि आवाहनार्थे नवरत्नखचित दिव्य सिंहासनं समर्पयामि मंगलवाद्य महनीय गुणात्मने पद्मनाभकराम्भोज परिष्काराय मङ्गलम् भवद्भिः अनुज्ञातः पुण्याहं वाचयिष्ये ओम भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि तद्भगवाननुमन्यताम् भगवानेन स्वनीयां यस्वरूपस्थितिप्रवृत्तिस्वदेशदैकरतेन अनेनात्मन स्वार्थस्वकर्तृभावेन स्वकीयकल्याणदम लक्ष्मीपूजाकर्मणि अखिलपरिजनपरिच्छदान्वितं स्वात्मानं स्वयमेव प्रीतं कारयितुमुपक्रमते ओम भगवान् पवित्रम् ओम वासुदेवः पवित्रं तत्पादौ पवित्रं तत्पादोदकं पवित्रं पवित्रमन्त्रमनुसन्धाय तत्सत्पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् येष परा प्रकृतिः येष तत्परं ब्रह्म येष तत्परमात्मा चतुर्विधः सर्वज्ञः सर्वेश्वरः समृद्धिर्वसि स्वात्मादमाराधयन् अन्योनातिरणन्तः वीतदुरितभयक्रोधः निर्दोषः निरवदिष्टो भगवान् दीर्घायुरस्तु दीर्घायुष्यं भगवान् वासुदेवः करोति सुमनदः सौमनदस्यमस्तु सौमनस्यं भगवान् वासुदेवः करोति अक्षतिरर्चितं चास्तु अक्षतमरोगं कुशलं भगवान् वासुदेवः करोति शिवं पाणीयमस्तु शिवं पाणीयं भगवान् वासुदेवः करोति ओम भगवान् वासुदेवो वर्धताम् ओम भगवान् संकर्षणो वर्धताम् ओम भगवान् प्रद्युम्नो वर्धताम् ओम भगवान् अनिरुद्धो वर्धताम् ओम भगवान् पुरुषो वर्धताम् ओम भगवान् सत्यो वर्धताम् ओम भगवान् अच्युतो वर्धताम् ओम भगवान् अनन्तो वर्धताम् शुद्धजेस्तु परो देवो वासुदेवोस्तु शुद्धजे संकर्षणः शुद्धजेस्तु प्रद्युम्नश्चास्तु शुद्धजे अनिरुद्धः केशवश्च श्रीमन्नारायणस्तथा इत्थमेकाजनं प्रोक्तं पुण्याहं दीक्षितोत्तमैः वाचयित्वा च तद्भिस्त्वमात्मानं प्रोक्षयेत् पुरा ओम यत्पुण्यं नक्षत्रं
तद्भट्कुर्वीयोजुषम् यदा वै सूर्य उदेति अथ नक्षत्रम् नैति यावति तत्र सूर्यो गच्छेत् यत्र जघन्यम् पश्येत् तावति कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते कर्मणः पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु कर्मणः पुण्याहं स्वस्ति भवन्तो ब्रुवन्तो कर्मणे स्वस्ति ॐ वृद्ध्यास्पहव्यैर्नमसोपसद्य मित्रं देवं मित्रधेयन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतञ्जीवेम शरदः सवीराः कर्मणः पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो कर्म रुध्यताम् ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपोजास्विन्द्रः अग्नीया गर्भं दधिरे विरूपास्थानः पश्यद्गस्यो न भवन्तो यासा राजा वरुणो याति मध्ये सत्यान्ते अवपश्यन् जनानाम् मधुस्युतः याः पावकास्थानः पश्यद्गस्यो न भवन्तो यासाम् देवादिविगृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीम् पयसोऽन्द्रन्ति शुक्रास्तानः पश्यद्गस्यो न भवन्तो शिवेन मा चक्षुषा पश्यता पश्यवजातनुभोपस्पृशतत्वजम् मे सर्वागुम् अग्निगुम्रप्स्पृशतो हुवे गोमयिवर्चोपलमोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विदर्शनिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनबोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीच्यते अग्ने क्रत्वा क्रतुगुम्रणो एत्ते पवित्रमर्चिः अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदम् ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनवो वीतपृष्ठाः तजामदन्तस्तदमाद्येषु वयज्ञस्यामपतयोरगीना वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीता बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने रक्षैः पुनाहि मा येन देवा पुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संहृतगोरसम् सर्वगोसभूतमश्नादि सदिदम् मातरिश्वरा पावमानीर्यो अध्येति ऋषिभिः संहृतगोरसम् तस्मै सरस्वती दुहे क्षीरकम् सर्पिर्मधूदकम् पावमानी स्वस्तिजनीः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतम् पावमानीर्दिशन्तु नः इमम् लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्तिजनीः सुदुःखा हि कृतश्रुतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतम् हितम् येन देवा पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यम् पवित्रम् शतोऽद्यामगुम् हिरण्मयम् तेन ब्रह्मविदो भयम् भूतम् ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदा मूर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः
स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् षण्णो अस्तुद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः वाद्यम् Bye.
भगवदाज्ञजा भगवत्कैङ्कर्यरूपं लक्ष्मीपूजाकर्मणि कैङ्कर्यस्य मध्ये करिष्यमाणकुङ्कुमार्चनकर्मणि यजमानस्य कुलगोत्रोद्भवस्य भक्तजनास्य सर्वेषां भक्तजनानाम् உங்களுடைய கோத்திரம் பேர் வீட்டாருடைய பேர் நட்சத்திரம் இதை எல்லாமே மனசுல ஸ்மரணம் பண்ணிட்டு சொல்லக்கூடிய சங்கல்பத்தை வாங்கி திருப்பி சொல்லணும் சொல்லுங்க மம मम सर्वेषां सहकुटुम्बानां क्षेम क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्धि सिद्ध्यर्थं श्री पद्मावती महालक्ष्म्याः परिपूर्ण कृपाकटाक्ष सिद्ध्यर्थं तद्वारा अलक्ष्मीः नाशय द्वारा महालक्ष्म्याः अनुग्रह सिद्ध्यर्थं सर्व मंगलानि अवाप्त्यर्थं लोकक्षेमार्थं कुङ्कुमार्चन पूजां वयं करिष्यामः நமஹான்னு சொல்லும்போது குங்குமத்தை எடுத்து இலையில சேர்த்துட்டே வரணும். ஒரு நாமம் சொல்லும் போதும் அந்த நாமத்தை வாங்கி திருப்பியும் சத்தமா சொல்லணும். ஓம் நமஸ்தே சிந்துதனஜே நமஸ்சந்திர சகோதரி நம ஸ்ரீவத்சவாசின்யை த்ரையந்தாத்யை நமோ நமः ஜனன்யை சர்வலோகானாம் ரமண்யை ஷார்ங்கதன்வனः மங்களானாம் அதீஸ்வர்யை ஸ்ரீயைஸ்தாத் நித்யமங்கலம். ஓம் प्रकृत्यै नमः ओम विकृत्यै नमः ओम विद्यायै नमः ओम सर्वभूतहितप्रदायै नमः ओम श्रद्धायै नमः ओम विभूत्यै नमः विभूत्यै नमः ओम सुरभ्यै नमः ओम परमात्मिकायै नमः ओम वाचे नमः ओम पद्मालयायै नमः ओम पद्मायै नमः ओम शुचये नमः ओम स्वाहायै नमः ओम स्वधायै नमः ओम सुधायै नमः ओम धन्यायै नमः ओम हिरण्मय्यै नमः ओम लक्ष्म्यै नमः ओम नित्यपुष्टायै नमः ओम विभावर्यै नमः ओम आदित्यै नमः ओम दित्यै नमः ओम दीप्तायै नमः ओम वसुधायै नमः ओम वसुधारिण्यै नमः ओम कमलायै नमः ओम कान्तायै नमः ओम क्षमा
क्षमायै नमः ॐ क्षमायै नमः ॐ क्षीरोदसम्भवायै नमः ॐ क्षीरोदसम्भवायै नमः ॐ अनुग्रहपरायै नमः ॐ अनुग्रहपरायै नमः ॐ बुद्धये नमः ॐ बुद्धये नमः ॐ अनघायै नमः ॐ अनघायै नमः ॐ हरिवल्लभायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्तायै नमः ॐ पद्महस्तायै नमः ॐ पद्माक्ष्यै नमः ॐ पद्माक्षै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै नमः ॐ रमायै नमः ॐ पद्ममालाधरायै नमः ॐ पद्ममालाधरायै नमः ॐ देव्यै नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धायै नमः ॐ पुण्यगन्धायै नमः ॐ सुप्रसन्नायै नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्दिरायै नमः ॐ इन्दिरायै नमः ॐ इन्दुशीतलायै नमः ॐ इन्दुशीतलायै नमः ॐ आह्लादजनन्यै नमः ॐ आह्लादजनन्यै नमः ॐ पुष्ट्यै नमः ॐ पुष्ट्यै नमः ॐ शिवायै नमः ॐ शिवायै नमः ॐ शिवकर्यै नमः ॐ शिवकर्यै नमः ॐ सत्यै नमः ॐ सत्यै नमः ॐ विमलायै नमः ॐ विमलायै नमः ॐ विश्वजनन्यै नमः ॐ विश्वजनन्यै नमः ॐ तुष्ट्यै नमः ॐ तुष्ट्यै नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ प्रीतिपुष्करण्यै नमः ॐ शान्तायै नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रियै नमः ॐ श्रियै नमः ॐ भास्कर्यै नमः ॐ भास्कर्यै नमः ॐ बिल्वनिलयायै नमः ॐ बिल्वनिलयायै नमः ॐ वरारोहायै नमः ॐ वरारोहायै नमः ॐ यशस्विन्यै नमः ॐ यशस्विन्यै नमः ॐ वसुन्धरायै नमः ॐ वसुन्धरायै नमः ॐ उदाराङ्गायै नमः ॐ उदाराङ्गायै नमः ॐ हरिण्यै नमः ॐ हरिण्यै नमः ॐ हेममालिन्यै नमः ॐ हेममालिन्यै नमः ॐ धनधान्यकर्यै नमः ॐ धनधान्यकर्यै नमः ॐ सिद्धये नमः ॐ सिद्धये नमः
ఓం స్త్రైణ సౌమ్యాయై నమః ఓం స్త్రైణ సౌమ్యాయై నమః ఓం శుభప్రదాయై నమః ఓం శుభప్రదాయై నమః ఓం నృపవేష్మగతానందాయై నమః ఓం నృపవేత్పవదానందాయై నమః ఓం వరలక్ష్మ్యై నమః ఓం వరలక్ష్మ్యై నమః ఓం వసుప్రదాయై నమః ఓం వసుప్రదాయై నమః ఓం శుభాయై నమః ఓం శుభాయై నమః ఓం హిరణ్యప్రాకారాయై నమః ఓం హిరణ్యప్రాకారాయై నమః ఓం సముద్రతనయాయై నమః ఓం సముద్రతనయాయై నమః ఓం జయాయై నమః ఓం దయాయై నమః ఓం మంగళాదేవ్యై నమః మంగళాదేవ్యై నమః ఓం విష్ణువక్షస్థలస్థితాయై నమః ఓం విష్ణువక్షస్థలస్థితాయై నమః ఓం విష్ణుపత్న్యై నమః ఓం విష్ణుపత్న్యై నమః ఓం ప్రసన్నాక్ష్యై నమః ఓం ప్రసన్నాక్షై నమః ఓం నారాయణ సమాశ్రితాయై నమః ఓం నారాయణ సమాశ్రితాయై నమః ఓం దారిద్ర్యధ్వంసిన్యై నమః ఓం దారిద్ర్యధ్వంసిన్యై నమః ఓం దేవ్యై నమః ఓం దేవ్యై నమః ఓం సర్వోపద్రవనాశిన్యై నమః ఓం సర్వోపద్రవనాశిన్యై నమః ఓం నవదుర్గాయై నమః ఓం నవదుర్గాయై నమః ఓం మహాకాళ్యై నమః ఓం మహాకాళ్యై నమః ఓం బ్రహ్మ విష్ణు శివాత్మికాయై నమః ఓం బ్రహ్మ విష్ణు శివాత్మికాయై నమః ఓం త్రికాలజ్ఞాన సంపన్నాయై నమః ఓం త్రికాలజ్ఞాన సంపన్నాయై నమః ఓం భువనేశ్వర్యై నమః ఓం భువనేశ్వర్యై నమః ఓం శ్రీ పద్మావత్యై నమః ఓం శ్రీ పద్మావత్యై నమః నానావిధ పరిమళ పత్ర పుష్పాణి కుంకుమాని సమర్పయామి అలమేల్ మంగ అలమేల్ మంగ పాహి మా పాహి అలమేల్ మంగ సర్వమంగళ పాహి అలమేల్ మంగ సుసహస్ర నయన అలమేల్ మంగ ముక్తి నిలయ పాహి అలమేల్ మంగ మృత్యు భయ భంజన అలమేల్ మంగ శ్రీ మహాభోగ అలమేల్ మంగ
ॐ